श्रीमन्नारायणीयं दशकं 98 यस्मिन् एतद् विभातं यत इदमभवद् येन चेदं ययेतद् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। जन्मातो कर्म नाम स्फुटमिह गुणदोषादिकं वान यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी विप्रच्छक्तिररूपः अपि च बहुतर रूपोव बाध्यद्बुधात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। नो तिर्यञ्चं न मर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सद्वापि ते रूपमाहुः। शिष्टं यद्निषेधे सति निगमशतैर्लक्षणा वृत्तितस्तत् कृच्छ्रेण वेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। मायायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः बोधघ्रामेन्द्रियाद्यैः अपि सकलजगत् स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वं कमट इव पदानि आत्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। शब्दब्रह्मेति कर्मेति अणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्मा वितं तत्तु तत्त्वं प्रेक्षा मात्रेण मूल प्रकृति विकृतिकृत् कृष्ण तस्मै नमस्ते। सत्त्वेन सत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा दत्ते या सावविद्या गुणपनिमदिवत् विश्वदृश्यावभासं विद्या त्वं सैव याता श्रुतिवचनलवैर्यत्कृपा स्यन्दलाभे संसारारण्यसद्यः दृढन परशुताम् एति तस्मै नमस्ते। भूषासु स्वर्णवद्वा जगति घटशरा वादिके मृत्तिकावत् तत्त्वे संचिन्त्यमाने स्फुरति तदधुनापि अद्वितीयं वपुस्ते स्वप्नत्रष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोश्चयद्वद् विद्यालाभे तदैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। यद्भीत्योधेति सूर्यो दहति च दहनो वाति वायुस्तदान्ये यद्भीता पद्मजाद्या पुनरुचितबलीन् आहरन्तेनु कालं येनैवारोपिता प्राङ् निजपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमभिभवते कृष्ण कुर्मः प्रणामम्। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्रक्ष्यरस्यैकवाच्यं त्रिशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं तिस्रोऽवस्थाभिधन्तं
त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वाम्। सत्यं शुद्धं विबुद्धं जयति तव वपुः नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगण व्यञ्जनाधारभूतं निर्मूलं निर्मलं तन् निरवधि महिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपम परमानन्द सान्द्र प्रकाशं दुर्वारं द्वादशारं त्रिशद परिमिलत् षष्टिपर्वाभिवीतं सम्भ्राम्यत् क्रूरवेगं क्षणमणुजगदाश्चिद्य सन्धावमानं चक्रं ते कालरूपं व्यतयतु न तु मां त्वत्पदै कावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वमयौगात् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वमयौगात्। శ్రీ హరయే నమః. శ్రీ పొన్ను గురువాయూరప్పనే శరణం. శ్రీ చోటానికரை భగవతి అమ్మయే శరణం. ఆనంద చిన్మయనే శరణం. నారాయణ అఖిల గురో భగవన్నమస్తే. సర్వత్ర గోవిందనామ సంకీర్తనం. గోవింద గోవింద.